दशकं 28 लक्ष्मी स्वयंवरः अमृतप्रादुर्भावः च करलं तरलानलं पुरस्तात् जलधेरुद्विजगालकालकूटम् अमरस्तुतिवादमोदनिघ्नो गिरिशस्तन्निपपो भवत्प्रियार्थं विमतत्सु सुरासुरेषु जाता सुरभिस्तां ऋषिशून्यदास्त्रिधामन् हयरत्नम् अभूत् इते भरत्नं द्युतरुश्चाप्सरससुरेषु तानि जगदीशभवत्परा तदानीं कमनीया कमला बभूव देवी अमलामवलोक्य यां विलोलः सकलोऽपि स्पृहयां बभूव लोकः। नमस्तेऽस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तुते। महालक्ष्मी अवतारम् त्वयि दत्तहृदे तदैव देव्यै त्रिदशेन्द्रो मणिपीठिकां व्यतारीत् सकलोपहृताभिषेचनीयैः ऋषयस्तां श्रुतिगीर्भिरभ्यषिञ्चन् अभिषेकजलानुपातिमुग्धत्वदपाङ्गैरवभूषिताङ्गवल्लीं मणिकुण्डलपीतचेलहारप्रमुखैस्तामराधयोन्वभूषन् वर्णस्रजमात्तभृङ्गनादां ददती सा कुचकुम्भमन्दयाना पदशिञ्चितमञ्जुनुपुरा त्वां कलितव्रीलविलासमाससाद गिरीशद्रुहिणादिसर्वदेवान् गुणभाजोऽप्यविमुक्तदोषलेशान् अवमृश्य सदैव सर्वरम्ये निहिता त्वय्यनयापि दिव्यमाला उरसा तरसा ममानितैनां भुवनानां जननीमनन्यभावां त्वदुरो विलसत्तदीक्षणश्रीपरिवृष्ट्या परिपुष्टमास विश्वम् अतिमोहनविभ्रमा तदानीं मदयन्ती खलु वारुणी निरागात् तमसः पदवीमदास्त्वमेनाम् अतिसम्माननया महासुरेभ्यः तरुणाम्बुदसुन्दरस्तदा त्वं ननु धन्वन्तरिरुत्थितोऽम्बुराशेः अमृतं कलशे वहन्कराभ्याम् अखिलार्तिं हरमारुतालयेश। धन्वन्तरि अवतारं सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। नारायणाखिलगुरो भगवन्नमस्ते। 27, 28 and 29 dashakams are to be read together. There should not be a break. Anyway, now since we are recording dashakam by dashakam, I am breaking. But when we do Narayaniyam, 27, 28 and 29 are to be done together, and then Sarvatra Govinda Nama Sankirtan. Thank you.